एवं सप्तदश प्रोक्ता यज्ञात्मनो एव तृप्यते सर्गलीला अतः तदर्थम सर्गोऽयं नान्यतेति निर्वृतम् वेदे सर्गोऽपि अयम् उक्त तस्मात् उभयतो महान् प्रथमतो महत्व सृष्टिमः देवेन दुर्मितर्केण परेण अनिमिषेण च जातक्षोभ भगवतो महान् आसीत् गुणत्रया देवेनेति अयं महान् न प्रकृतः किन्तु ब्रह्मणयो गौणवेशम्य जातः अतः तयो गुणा देवं परं कालस्येति देवं भगदीक्ष्या कामिति यावत् तत्सतु स्वरूप इदम् इत्थं तया वक्तुम् अशक्य इति दुर्वितर्कम् उक्तम् स कामो देव सम्बन्धी सो अकामेदिति श्रुते सच कामो न निरूपित इति निरूपणानां च तर्कः परोऽत्र परो पुरुषो अक्षरं वा स राजस अनिमिष काल तामस चक्रा निमित्त आपद्यन्ते कर्म स्वभावादेव अपि कालादिभेदः एते त्रिभि गुणैरपि जात क्षोभो अस्य तस्मात् भगवतः पुरुषोत्तमं महान् आसीत् एते भगवद्रूपा एवेति न तत्त्वप्रयोग गुणतयादिति सच्चिदानन्देभ्यो तद् अंशेभ्यो वा महत्व सकाशात् सकार्यस्य अहंकारस्य सृष्टिमः रजः प्रधाना इति रजा प्रधानम महत्व लिंग देव चौदीयात जात ससज्ज भूतादि वियदादि पंचस महान त्रिगुणात्मको अपि अहंकार सृष्टियार्थम रज प्रदानो जात स त्रिविधो अपि रजो भेद कर्तव्य तथापि भगवदीच्छया प्रेरकेण इत्या देव चौदीतादिति स जात एव त्रिविधो अपि पंचस ससर्जेति संबंध तथा भूतादि तामस स आकाशादि भूतानि पंच मात्रा च पंचेति एवं इंद्रियादि ज्ञाते इंद्रियाणि कर्म इंद्रियाणि प्राणादीनि ग्रागादीनि च प्रसुष्टवान् देवादीश तत् अभिमानिनि देवती दिगादीनं पंच भग्नादीनं मन अंतःकरण देवता चतुष्टयं च एवं पंचशक्ति लिंगो उत्पादितवान् इति अर्थः तर्हि ब्रह्माण्ड निर्माणं तानि च एकैकस्य सुष्ठु समर्थानि भौतिकं संहृत्य देवयोगेन हेममण्डलम् अवासृजत् तानि चेति असमर्थत्वा नपुंसक निर्देश चक्रा देवादेव अपि एकैकं कार्यार्थं क्षोभयितुम् अशक्यस् इति उक्तम् एकैकस्य प्रत्येकं ब्रह्माण्ड निर्माणे असक्त अतः सर्वभूतात्मना ब्रह्माण्डम् अतः संहृत्य भगवदीच्छया प्रकाश बहुलं सुवर्णमयं ब्रह्माण्डम् असृजत् अवोपसर्गो नानार्थमपि प्रकृति रक्षावाचकम् दृढमना ईश्वरं वृद्धि क्षयं मण्डलम् असृजति तथा प्रविष्टो भगवान् नारायणो जादित्यः स इति च सो असहिष्ट अब्धिसलिले आण्डकोशो निरात्मक साग्रं वै वर्षसहस्रम् अनुवासाद् आति ईश्वरम् अब्धिसलिले इति च प्रलयोदके पूर्वमा समुद्र निर्माणम् अपयव ससर्जयति वाक्याच सैव अंड कमल कोशात्मको जातः यथा अंडात् पक्षी भवति एवं कोशात्मको जात स अंडकोश इति उच्यते सही भगवत् अर्थं सुष्ट इति न अन्यत्र प्रवेशमर्हति अतो निरात्मकम् एव सम्पूर्णं वर्ष सहस्रम् असहिष्ट ततो भगवान् अनुत्पन्नम् अन्तरम् अवासीत ततेव वासं कृत्वा तम प्रविवेशति वा तत प्रयोजनात् जिज्ञासा न कर्तव्य इत्यादि एवं नारायणत्वं मुक्त्वा तस्मात् पद्म उद्भवमः तस्य नाभेरिति तस्य नाभे अभूत् पद्मं सहस्र अर्क उदीरिति सर्वज जीव निष्कार्या उक्त्वा यत्र स्वयं अभूत् पाकृत पद्मवत् तस्य विकास जननं सूर्यात् अपेक्षार्थमः सहस्रार्क तेभ्यो अपि अधिकादिति न केवलं तस्य जगत् प्रकाशकत्वं किन्तु जगत् आधारत्वमपि सर्वजीवानां समूहस्थानमिति च उत्पादकं च तदेवेत्यः यत्र कमले स्वयं भगवान् एव स्वराट् ब्रह्मा भूत तथा सर्वं भविष्यति यथा ब्रह्मणां सकाशात् सृष्टिः भवति तदुपायमः स्वानुविष्ट इति स्वानुविष्टो भगवता यस्येते शरीरासे
लोक संस्थम यथा पूर्वम निर्ममे संस्थयासे भगवता स अनुविष्ट प्रविष्ट को भगवान इति आकांक्षमा यसेति च सलिलमेव आशयो गृहम् नारायण इत्यर्थ तथा किं जातम तत्र लोक संस्थामिति लोकानां सम्यक अवस्था जाति गुण स्थान भेदेन यथा पूर्व कल्पे स्थिता न अस्या सृष्टि तथा सति को विशेष इत्याशंक्यमाह संस्थयाम सयति अतः स्वयमेव भगवान तथा सीत आकृति मात्र समतातु प्रवेण एवं सर्वविदा मूल सृष्टि निर्मित कार सृष्टि निर्मणे प्रथम तान सृष्टि में ससर्जति भी कारण कार्य भेदेन ससर्ज छाया अविद्या पंच पर्वा आवरणम अग्रत तामिस्तम अन्यतामिस्तम